वीणाधरे विपुलमङ्गलदानशीले भक्तार्तिनाशिनि विरञ्चि हरीश वन्दे कीर्तिप्रदेखिलमनो रथदे महारे विद्याप्रदायिनि सरस्वति नौमि नित्यं विद्याप्रदायिनि सरस्वति नौमि नित्यं। नमो नमः। नमस्कारः। संस्कृत भारत्या प्रवाहितायाम् अस्यां सत्कथा मंदाकिन्याम् अद्य अहं भवतां सम्मुखे विवेकानन्दस्य जीवनं सन्देशश्च इति विषयं स्वीकृत्य आगतोऽस्मि। वस्तुतः कथा एव तादृशमाध्यमः अस्ति येन कठिनविषये अपि सरलतया सहजतया बोधयितुं शक्नुमः। कोऽपि विचारः भवेत्, कापि घटना भवेत्, किमपि चिन्तनं भवेत्, यदि कथामाध्यमेन प्रस्तूयते तदा सहजतया तस्य अवगमनं भवति, अवबोधनं च भवति। अत एव संस्कृतभारत्या प्रकल्पोऽयं परिकल्पितः। कथासु ये जना रसं प्राप्नुवन्ति तेषां मनः अन्यत्र न रमते। कथा श्रवणे कथने कश्चित् विशिष्टस्य एव आनन्दस्य अनुभूतिः भवति। कवि बिल्हणेन अपि उक्तं, कथासु ये लब्धरसः कवीनां ते नानुरज्यन्ते कथान्तरेषु न ग्रन्थिपर्णप्रणयाश्चरन्ति कस्तूरिका गन्ध मृगास्त्रणेषु। यथा कस्तूरी मृग भवति स ग्रन्थिपर्णं नामकं पादपम् एव खादति, अन्य पादपं तस्मै न रोचते। तथैव ये जना कथासु लब्धरसा भवन्ति, कथासु आनन्दं प्राप्नुवन्ति, तेषां मनः अपि अन्यत्र न रमते। इदानीं स्वकीय विषयं प्रति गच्छाम्यहं। मित्राणि, कोऽपि देशः भवेत्, कोऽपि समाजः भवेत्, तादृशकालः आगच्छति एव यदा सर्वत्र निराशा भवति। तादृशं वातावरणं भवति यत् किमपि न लक्ष्यते, सर्वत्र अन्धकारः एव अन्धकारः प्रतिभाति। यदि वयं किमपि कर्तुम् इच्छामः तदा अस्माकं मनसि विचाराः एव न आगच्छन्ति। समाजे शैथिल्यं भवति। समाजस्य दशा श्रान्ता क्लान्ता भ्रान्ता च भवति। कोऽपि मार्गदर्शकः न भवति। तादृशे काले अस्माकं देशस्य विशेषता वर्तते। तादृशे काले कोऽपि महान् पुरुषः अवतरति। कस्यापि तादृशस्य पुरुषस्य जन्म भवति यः अस्माकं मार्गदर्शनं करोति, अस्माकं कृते प्रेरणास्पदं भवति, प्रेरणादायकं भवति। तादृश एव महापुरुषः अस्ति स्वामी विवेकानन्दः। स्वामी विवेकानन्दः भारतस्य पर्यायः अस्ति वस्तुतः। यदा वयं विवेकानन्दस्य वार्तां कुर्मः तदा अस्माकं मनसि रवीन्द्रनाथ ठाकुर महोदय उक्तं तद् आगच्छति एव। रवीन्द्रनाथ ठाकुर महोदयेन उक्तं, यदि भवान् भारतं ज्ञातुम् इच्छति तर्हि विवेकानन्दं पठतु। यदि भवान् भारतस्य स्पन्दनम् अनुभवं कर्तुम् इच्छति तदा विवेकानन्दस्य परिशीलनं करोतु। एतावदेव न, तेन उक्तं यत् विवेकानन्द साक्षात् भारतं विवेकानन्दे एव अस्ति। विवेकानन्दे प्राचीन आधुनिकयो, प्राच्य पाश्चात्यो, आदर्श व्यवहारयो, विज्ञान आध्यात्मयो कश्चित् विशिष्टमेव मिश्रणम् अस्ति। तादृशस्य विवेकानन्दस्य जन्म 63-1800 वर्षे जनवरी मासस्य 12 दिनाङ्के कोलकाता नगरे अभवत्। तस्य मातुर्नाम
भुवनेश्वरी देवी पिता अधिवक्ता विश्वनाथ दत्तः आसीत्। बाल्यकालाद् एव आरम्भत एव विवेकानन्दः विचारशील तर्कशील कुशाग्रः आसीत्। विवेकानन्दस्य बाल्यकालस्य नाम नरेन्द्रः आसीत्। नरेन्द्रः साहसी निर्भीकः अपि आसीत्। एकवारं कुत्रापि नरेन्द्रः क्रीडति स्म। तदा केनचित् वृद्धेन उक्तं यत् तत्र मा गच्छतु, तस्मिन् वृक्षे कोऽपि दैत्ये निवसति। यदि भवान् तत्र गमिष्यति तदा दैत्ये भवतः भक्षणं करिष्यति, भवन्तं खादयिष्यति, अतः तत्र न गन्तव्यम्। परं तदा एव नरेन्द्रस्य मनसि चिन्तनं जातम्, इदानीं तु तत्र गन्तव्यमेव। स द्रष्टुम् इच्छति कीदृशः भवति दैत्यः, स कथं खादयिष्यति माम् इति। स प्रातः एव तत्र गतवान्, तस्मिन् वृक्षे आरूढवान्, सायङ्कालपर्यन्तं तत्रैव स्थितवान्, प्रतीक्षां कृतवान् कदा दैत्य आगमिष्यति इति। परं सायङ्कालपर्यन्तम् अपि दैत्यं न आगतवान्। तदा सः ततः गृहम् आगतः। तादृशः साहसः आसीत् बाल्यकाले एव विवेकानन्दस्य। विवेकानन्दस्य परिवारे कीदृशाः संस्काराः आसन् इत्येतस्य एका घटना अस्ति। केनचित् प्रेरितः विवेकानन्दः स्वकीयपितरम् एकं प्रश्नं पृष्टवान्। विवेकानन्देन उक्तं, पिता, भवान् मम निमित्तं कियत् धनं स्थापितवान्, कियत् धनम् अस्ति मद्जीवनार्थं भवतः पार्श्वे, भवतः समीपे। पिता अचम्बितः। स चिन्तयति कीदृशोऽयं प्रश्नः। स नरेन्द्रं स्वीकरोति, दर्पणं प्रति गच्छति, दर्पणं दर्शयति, पुनः वदति, अत्र दर्पणं पश्यतु, पश्यतु कियत् सुन्दरं शरीरम् अस्ति भवतः, कीदृशी नासिका वर्तते, कीदृशं तेजोमयं मुखमण्डलम् अस्ति, कीदृशे नेत्रे स्तः। एतत् एव धनं मया तुभ्यं दत्तम् अस्ति। किम् एतत् पर्याप्तं नास्ति? इदानीम् एतस्य धनस्य उपयोगः भवान् कथं करिष्यति इति वदतु। यदि भवान् एतस्य धनस्य उपयोगः केवलं स्वनिमित्तं करोति तदा कोऽपि लाभः नास्ति। एतस्य उपयोगः समाजनिमित्तं भवेत्, देशस्य निमित्तं भवेत्, राष्ट्रनिमित्तं भवेत्, तदा एव एतस्य धनस्य सार्थकता अस्ति। तादृशा संस्कारा प्राप्नुवन् नरेन्द्रः प्रवर्धमानः आसीत्। नरेन्द्रस्य एका इतोपि प्रवृत्तिः आसीत्। निर्धनानां कृते, वञ्चितानां कृते, पतितानां कृते तस्य हृदये सहानुभूतिः आसीत्, दया आसीत्। यदा कदापि स कमपि निर्धनं जनं पश्यति तदा यत्किमपि तस्य समीपे भवति तत्सर्वं तेभ्यः ददाति। स चिन्तनं करोति, अत्र मम देशे दरिद्रता किमर्थम् अस्ति। तस्य एतेन स्वभावेन तस्य माता कदाचित् दुःखी भवति। स एकस्मिन् दिने तं नरेन्द्रम् एकस्मिन् प्रकोष्ठे पिहितवती। नरेन्द्र प्रकोष्ठे पिहितः जातः, द्वारे तालः अपि स्थापितः। प्रकोष्ठे एकाकी एव आसीत् नरेन्द्र, केवलं तत्र एकं वातायनम् आसीत्। किञ्चित् कालानन्तरं नरेन्द्रः पश्यति यत् मार्गे एकः निर्धनः बालकः गच्छति। बालकस्य शरीरे वस्त्राणि न सन्ति। नरेन्द्रस्य हृदयः द्रवीभूतः जातः। स बालकम् आह्वयति, वदति, स्वीकरोतु एतानि वस्त्राणि,
स्वकीयवस्त्राणि अवतारयति, वातायनात् क्षिपति। वस्त्रहीन निर्धन बालक यदा वस्त्राणि प्राप्नोति तदा प्रसन्नमनेन गच्छति, प्रसन्नमनसा गच्छति। अत्र बालकद्वयम् अस्ति। एकः बालकः नरेन्द्रः प्रकोष्ठे परिबद्धः वर्तते, अपरः बालकः मार्गे वस्त्राणि स्वीकृत्य गच्छति। यह बालकः वस्त्राणि स्वीकरोति सः प्रसन्नचित्तः, परं यह स्वकीय वस्त्राणि ददाति सः इतोपि आनन्दमग्नः अस्ति। किञ्चित् समयानन्तरं माता द्वारम् उद्घाटितवती। तेन तया दृष्टं यत् नरेन्द्रस्य शरीरे वस्त्राणि एव न सन्ति। सा पृष्टवती। तदा नरेन्द्रेण सर्वापि वार्ताः उक्ताः। माता प्रसन्ना भवति। यदि एतादृशः कस्यापि पुत्रः अस्ति तदा प्रसन्नताया एव विषयः अस्ति। विवेकानन्दे जिज्ञासु अपि अस्ति। सः यत्र कुत्रापि गच्छति, यं कमपि तादृशं जनं पश्यति, कोऽपि सन्यासी अस्ति, परिव्राजकः अस्ति अथवा विद्वान् अस्ति, तदा तस्य समीपं गत्वा पृच्छति, किं भवान् ईश्वरं दृष्टवान्? परम् उत्तरं न प्राप्नोति, उत्तरमेव न लभ्यते। तस्य जिज्ञासा एवमेव प्रवर्धमाना आसीत्। सः अध्ययनशीलो अपि आसीत्, विद्यालये अध्ययनं कृतवान्। तस्य जिज्ञासा प्रतिदिनं वर्धते स्म। एकस्मिन् दिवसे सः स्वकीयभ्रात्रा सह दक्षिणेश्वरं गतवान्। दक्षिणेश्वरं तत् स्थानम् आसीत् यत्र स्वामी रामकृष्ण परमहंस महोदय स्वकीय आध्यात्मिकी साधनायां संलग्नो आसीत्। एतत् प्रथममेलनं रामकृष्ण परमहंस महोदयेन सह जातं विवेकानन्दस्य। प्रथमे एव मेलने रामकृष्ण परमहंस महोदयेन उक्तं, रे नरेन्द्र, एतावत् पर्यन्तं भवान् कुत्र आसीत्? बहु प्रतीक्षा कृता भवता। इदानीम् आगतवान् भवान्। अहं प्रतीक्षारतो आसन्। परं तत्र नरेन्द्रस्य मनसि तु अन्यदेव प्रचलति स्म। सः तदेव प्रश्नं पृष्टवान्, किं भवान् ईश्वरं दृष्टवान् वा? परम् अत्र तथा न आसीत् यथा पूर्वम्। अत्र तु प्रश्नस्य उत्तरम् अपि आसीत्। रामकृष्ण परमहंस महोदयेन उक्तम्, आम् दृष्टवान्, तथैव दृष्टवान् यथा इदानीं भवन्तं पश्यामि। तावदेव न, इतोपि स्पष्टतया। पुनश्च यदि भवान् द्रष्टुम् इच्छति तदा दर्शयितुम् अपि शक्नोमि। नरेन्द्रः अचम्बितः। एषः प्रथम एव जनः यः तस्य प्रश्नस्य उत्तरं दत्तवान्। न केवलं दत्तवान्, अपि तु सम्यक्तया बोधितवान् अपि। इतः परम् उभयोर्मध्ये गुरु-शिष्य-सम्बन्धः विकसितः जातः। नरेन्द्र विद्यालये महाविद्यालये अध्ययनशीलो जातः। तत्र स प्राच्ये पाश्चात्ये भारतीय धर्मग्रन्थानामपि अध्ययनं करोति स्म। पाश्चात्यग्रन्थानाम् अपि परिशीलनं करोति स्म। सः निर्विवादरूपेण छात्राणां नेतृत्वं करोति। गते काले नरेन्द्रस्य पिता विश्वनाथ दत्तस्य देहान्तः जातः। पिता दिवङ्गतः। एतावत् पर्यन्तं यस्मिन् परिवारे सर्वापि सुखसुविधा आसीत्, इतः परं स्थितिः परिवर्तिता जातः। जीवननिर्वाहे अपि इदानीं सङ्कटम् आगतम्। सः साहाय्यं प्राप्तुं
रामकृष्ण परमहंस महोदयस्य समीपं गतवान्। तत्र गत्वा उक्तवान्, इदानीं मम परिवारस्य स्थितिः चिन्ताजनकः अस्ति, किमपि सहायतां करोतु। रामकृष्ण परमहंस महोदयेन उक्तं, तत्र मन्दिरम् अस्ति, मन्दिरं गच्छतु, पुनः प्रार्थनां करोतु, यत्किमपि भवान् इच्छति तत्सर्वं मिलिष्यति एव। नरेन्द्रः मन्दिरे गच्छति, तत्र गत्वा प्रार्थनां करोति। पूर्वं तस्य मनसि आसीत् यत् परिवारनिमित्तं किमपि भौतिकसंसाधनानां प्रार्थना करिष्यामि, परं तत्र गत्वा सः उक्तवान्, मदर्थं ज्ञानं ददातु, वैराग्यं ददातु, भक्तिं ददातु। स वारत्रयं तत्र गतवान्, 3 वारमपि तदेव याचितवान्। यदा स बहिः आगच्छति तदा रामकृष्ण परमहंस महोदय वदति, इतः परं भवतः परिवारे जीवननिर्वाहः कर्तुं योग्यं संसाधनानि भविष्यन्ति एव। कालः एवमेव जातः। उभयोर्मध्ये सम्बन्धः इतोपि प्रवर्धमानः आसीत्, विकसितः आसीत्, प्रगाढसम्बन्धः जातः। यदा अनन्तरं शिष्यरूपेण परिव्राजकरूपेण नरेन्द्रः दीक्षां प्राप्तवान्, दीक्षानन्तरं यदा स्वामी रामकृष्ण परमहंसः रुग्णः अभवत्, तदा नरेन्द्र एव तस्य सेवा शुश्रूषा इत्यादि करोति स्म। परं किञ्चित् कालानन्तरं रामकृष्ण परमहंसः अपि दिवङ्गतः। इतः परम् इतोपि परिस्थितिः परिवर्तिता जाता। रामकृष्ण परमहंसस्य परलोकगमनानन्तरं तत्र संकटग्रस्तः नरेन्द्रः रामकृष्ण परमहंस महोदयस्य शिष्यै सह निवसति। ते तत्र निवासयोग्यं भवनम् अपि न आसीत्। जीर्णशीर्णभवने नरेन्द्रः स्वामी विवेकानन्दः अन्ये सखानां स्वीकृत्य निवसति। यदा दिवसः भवति तदा आतपः आगच्छति, वर्षा ऋतौ वर्षायाः जलमपि तत्र भवने आगच्छति। जीर्णशीर्णं भवनम् आसीत्। चतुर्षु अपि तत्र धारयितुं वस्त्राणि एव न सन्ति, खादितुं भोजनं न आसीत्। तादृशी दारिद्र्यतापूर्णस्थितिः आसीत्। यदा एकः भिक्षाटनं कर्तुं बहिर्गच्छति, यतोहि एकमेव तत्र दीर्घयुतकम् अस्ति, तद्धृत्वा बहिर्गच्छति, अन्ये जनाः तत्रैव स्थिताः भवन्ति। यदा सः आगच्छति तदा अपरः गच्छति। तादृशी स्थितौ अपि विवेकानन्दस्य मनसि दृढसङ्कल्पः आसीत्। तस्य मनसि तदापि तादृशः एव आत्मविश्वासः, तादृशम् एव आत्मबलम् आसीत्। तस्य चिन्तनम् आसीत्, कीदृशी अपि स्थितिः भवेत्, रामकृष्ण परमहंसस्य ये विचाराः सन्ति तान् विश्वस्य कोणे कोणे प्रेषयिष्यामि। तस्य गुरुभ्राता एतत् सर्वं श्रुत्वा वदति, नरेन्द्र, एतत् कथं सम्भविष्यति इति। तदा विवेकानन्देन उक्तं यत् विचारेषु महती शक्तिः भवति। यदि भवान् गहन अरण्ये गत्वा कस्यचित् गुहायाम् अपि सकारात्मकरूपेण चिन्तनं करोति, विचारं करोति, तदा एकस्मिन् दिवसे ते विचाराः समग्र संसारे विकीर्णा भविष्यन्ति इति निश्चितमेव। आवश्यकता अस्ति तत्र आत्मबलस्य, आत्मविश्वासस्य।
तादृश आत्मविश्वासं स्वीकृत्य विवेकानन्दः समग्र भारतस्य भ्रमणं कृतवान्। तस्य एतादृशी इच्छा आसीत् यत् साक्षात् प्रत्यक्षरूपेण भारतीयजनानां जीवनं द्रष्टुम् इच्छति सः। भ्रमणं कृत्वा सः कन्याकुमारी पर्यन्तं गतवान्। अनन्तरं तत्रैव ध्यानमग्नः जातः। तत्रैव सः भारतस्य दुर्दशाविषये चिन्तनं कृतवान्। भारतस्य एतादृशी दुर्दशा किमर्थम् अस्ति? भारतस्य उद्धार कथं भविष्यति? कथं जनानां दुःखं दूरं भविष्यति? एतत् सर्वं सः तत्र विचारितवान्। तत्रैव विवेकानन्दः सङ्केतं प्राप्तवान्। इदानीं समयः आगतः यत् भारतस्य धर्मस्य दर्शनस्य विचाराणां परिचयः पाश्चात्यदेशेषु अपि भवेदिति। तदा एव सः अमेरिका विदेशे आयोजिता है धर्मसभा विषये ज्ञातवान्। पुनः तत्र गन्तुम् उद्यतः जातः, परं तस्य समीपे तावत् धनं न आसीत्। यदा सः भ्रमणशीला आसीत् तदा एव विवेकानन्दस्य शिष्य अभवत् खेतड़ी महाराजा अजित सिंहः। अजित सिंह एव स्वामी विवेकानन्दस्य अमेरिका गन्तुं सर्वापि व्यवस्था कृतवान्। यदा सः गन्तुम् उद्यतः तदा तस्य समीपे किञ्चिदेव धनम् आसीत्। तदेव स्वीकृत्य समुद्रमार्गेण विवेकानन्दः अमेरिकादेशं प्रति गच्छति। यदा सः सागरे गच्छन् अस्ति तदा तत्र वीचय आगच्छन्ति, विलीना भवन्ति। तदा एव तस्य मनसि उद्वेलनं जातं। यथा तरङ्गा आगच्छन्ति तथैव तस्य हृदये तरङ्गा उद्भवन्ति। तस्य मनसि विचारः आगतः। तद् एवम् अस्ति, यह उथल पुथल उत्ताल लहर पथ से न डिगाने पाएगी, पतवार चलाते जाएंगे मंजिल आएगी आएगी, पतवार चलाते जाएंगे मंजिल आएगी आएगी। लहरों की गिनती क्या करना, कायर करते हैं करने दो, तूफानों से सहमे जो है पल पल मरते हैं मरने दो। चिर पावन नूतन बीज लिए मनु की नौका तर जाएगी, पतवार चलाते जाएंगे मंजिल आएगी आएगी, पतवार चलाते जाएंगे मंजिल आएगी आएगी। स्वकीय यात्रां समाप्य स्वामी विवेकानन्दः अमेरिकादेशं प्राप्तवान्। अमेरिकादेशे तत्र कोऽपि परिचितः न आसीत्, केनापि सह परिचयः न आसीत्। तदा विवेकानन्दः ज्ञातवान् यत् इदानीं धर्मसभा तु सितम्बर् मासे भविष्यति, सम्प्रति जुलै मासः वर्तते। तावत् पर्यन्तं कुत्र आवासः करणीयः, कोऽपि परिचितः अपि नास्ति। सः चिन्तां कृतवान्, परं तस्मिन्नेव क्षणे तस्य मनसि
कोऽपि विचार उद्भूतः। तस्य मनसि विचारः आगतवान् यत् सर्वमपि स्वामी रामकृष्णपरमहंसस्य आशीर्वादेन सिद्धं भविष्यति। तथा अभवदपि। केनापि भद्रजनेन तत्र तस्य निमित्तम् आवास इत्यादि व्यवस्था परिकल्पिता। सितंबर मासः अपि आगतः। तद्दिनम् अपि आगतं यदा स्वामी विवेकानन्दस्य उद्बोधनं धर्मसभायां मध्ये आसीत्। सः यदा उद्बोधयितुं मञ्चे गतवान् ततः पूर्वं तत्र कोऽपि न जानाति स्म विवेकानन्दः कः इति। परं यदा सः प्रथमम् एव वाक्यम् उक्तवान्, अमेरिका निवासिनः मम बान्धवाः भगिन्यश्च, इतः परं तत्र विवेकानन्दः एव आसीत्। उद्बोधनानन्तरम् अन्यस्य चर्चा एव न आसीत्, केवलं विवेकानन्दः एव। यदा जनाः गन्तुम् उद्यता भवन्ति तदा तावदेव पर्याप्तं भवति स्म यत् इदानीं भवतां समक्षे विवेकानन्दः आगमिष्यति इति। जनाः विवेकानन्दस्य उद्बोधनं श्रोतुम् उद्यताः भवन्ति। 3 वर्षाणि यावत् विवेकानन्दः अमेरिका देशे, इंग्लैंड देशे प्रवासं कृतवान्। भारतस्य धर्मस्य, दर्शनस्य, वेदान्तस्य प्रचारप्रसारकार्यं कृतवान्। स्वामी रामकृष्णपरमहंसस्य विचारान् कोणे कोणे प्रेषितवान्। संघटितरूपेण कार्यं कृतवान्। वर्षत्रयानन्तरं तस्य इच्छा अभवत् इदानीं भारतं प्रति गन्तव्यम् इति। यदा सः भारते आगन्तुम् उद्यतो आसीत् तदा एकेन शिष्येन पृष्टम्, एतावत् पर्यन्तं भवान् अमेरिका मध्ये उषितवान्, इदानीं भारतं गन्तुम् इच्छति, तदा कथम् अनुभवति? विवेकानन्देन उक्तम्, इतः पूर्वं तु मम देशः मदर्थं सर्वमपि आसीत्, इदानीं तु तस्य कणं कणमपि मम कृते तीर्थस्थानम् अस्ति। इदानीं मम इच्छा अस्ति भारतमातुक्रोडे गत्वा क्रीडामि, तत्र एव शयनं करिष्यामि इति। पुनः शिष्येण उक्तं, भवान् अमेरिकायां सर्वविध सुखसुविधापूर्वकं जीवनं यापितवान्, तत्र तु भारतमध्ये तु अभावः अस्ति, अत्र भवतः मोहः जातः वा? तदा विवेकानन्देन उक्तम्, अधिगतपरमार्थान् पण्डितान् मावमंस्ता तृणमिव लघुलक्ष्मीर्नैव तान् सरुणद्धि अभिनवमदलेखा श्यामगण्डस्थलानां न भवति विषतन्तुर्वारणं वारणानाम्। स्वामी विवेकानन्दः भारतम् आगतवान्। तस्य आगमनात् पूर्वमेव विवेकानन्दस्य कीर्ति समग्र भारते प्रसरिता आसीत्। यदा सः अत्र आगतवान् तस्य स्वागतम् अभवत्। स्वागतकाले विवेकानन्दः उक्तवान्, यत् किमपि मया कृतं तत् वस्तुतः मया न कृतं। तस्य पृष्ठे भारतस्य आध्यात्मिकी शक्ति वर्तते। तस्य पृष्ठे भारतस्य जनानाम् ऊर्जा वर्तते। अत एव अहं तत् कार्यं कर्तुं प्रवृत्तो अभवम्, अन्यथा तत् कार्यं भवितुमेव न शक्नोति। भारते अपि सः प्रवासः कृतवान्, समग्र भारते भ्रमणं कृतवान्, पुनः व्याख्यानं दत्तवान्। अनवरतकार्येण तस्य अनारोग्यं जातं, सः रुग्णः जातः।
युवावस्थायामेव समाधिं स्वीकृत्य विवेकानन्दः परलोकं प्रस्थितः। परम अस्माकं निमित्तम् अस्माकं कृते विवेकानन्देन सन्देशः प्रदत्तः अस्ति। यदि वयं तस्य अनुसरणं कुर्मः तदा अस्माकं कृते सफलता निश्चिता एव। विवेकानन्दस्य यत् सन्देशः अस्ति, उत्तिष्ठ जाग्रत प्राप्य वरान् निबोधत। यदि विश्वस्य जागरणम् आवश्यकं तदा प्रथमं भारतस्य जागरणं ततोपि आवश्यकम्। जागृतं भारतम् इत्युक्ते जागृतं विश्वम्। भारतस्य या आध्यात्मिक शक्ति अस्ति तस्य पुनर्जागरणम् आवश्यकम्। भारतः तदा एव विश्वस्य नेतृत्वं कर्तुं शक्नोति यदा एतस्य आध्यात्मिकी शक्ति पुनः तथैव जागरिता भवति यथा प्राचीनकाले आसीत्। तस्य स्पष्ट सन्देशः आसीत्, यावत्पर्यन्तं वयम् अस्माकं पूर्वजानां स्मरणं न कुर्मः, अस्माकं पूर्वजा कीदृशा आसन् इति न चिन्तयामः, तावत्पर्यन्तम् अग्रे गन्तुम् अशक्ताः एव। अपरः सन्देशः अस्ति शक्तिसंवर्धनम्। केवलम् आध्यात्मिक बलेन भारतं पुनः विश्वगुरु भवितुं न अर्हति। तन्निमित्तं शक्तिसंवर्धनमपि आवश्यकं, भौतिकबलमपि आवश्यकं। भौतिकबलं कथम् आगच्छति? तदा तेन उक्तं संगठनमाध्यमेन। यदा संगठनं भवति तदा एव बलं भवति। अस्माकं समाजे न्यूनता वर्तते। केचन लुण्ठका अत्र केवलं व्यापारनिमित्तम् आगतवन्तः। अत्र अस्माकं न्यूनतां दृष्ट्वा अस्माकं शासकाः अभवन्। अतः संगठनम् आवश्यकं, समाजे चैतन्यम् आवश्यकम्। सामान्यजनानाम् उपेक्षा मा भवेत्। सर्वेपि जनाः एकस्मिन्नेव सूत्रे स्थिता भवेत् इति तस्य स्पष्टः सन्देशः अस्ति। यदि संघटितकार्यशैली न भविष्यति तदा वयं विकीर्णा भवामः। विकीर्णा जनाः कोऽपि कार्यं कर्तुम् अशक्ताः एव। अतः संगठनम् आवश्यकम्। उक्तमपि संघे शक्ति कलो युगे। अतः यदि वयं संगठनमाध्यमेन कार्यं कुर्मः, समाजस्य जागरणं कुर्मः, तदा एव विवेकानन्दस्य अनुकरणं कर्तुं शक्नुमः। विवेकानन्दस्य जीवनं, तस्य सन्देशः अस्माकम् इदानीमपि मार्गदर्शनं करोति। संगठनविषये अन्ते अहम् एतदेव वदामि, माला टूटी तो मन के बिखर जाएंगे। माला टूटी तो मन के बिखर जाएंगे, कुछ इधर जाएंगे कुछ उधर जाएंगे। बाग से द्रोह करके क्यारियों मिलेगा भी क्या। जल पवन को तरस जाओगी, मेड़ ढह जाएगी, रूप लुट जाएगा। संपदा वन पशु सारी चर जाएंगे। माला टूटी तो मन के बिखर जाएंगे, माला टूटी तो मन के बिखर जाएंगे। नमो नमः। धन्यवाद।